श्री आदित्य द्वादशनाम स्तोत्रम् एकचक्रौ रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशो षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसु नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति एकचक्रौ रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशो षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसु नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति एकचक्रौ रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशो षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसु नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति एकचक्रौ रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशो षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसु नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति एकचक्रौ रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशो षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसु नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति एकचक्रौ रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशो षष्ठं चैव त्रिलोचनः
सप्तमं हरिदश्वश्च अष्टमं तु विभावसु नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति एकचक्रौ रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशो षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसु नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति एकचक्रौ रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशो षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसु नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति एकचक्रौ रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशो षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसु नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति एकचक्रौ रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशो षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसु नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति एकचक्रौ रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशो षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसु नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति एकचक्रौ रथो यस्य दिव्यः कनकभूषणः
स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशो षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसु नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति शेखचक्रौ रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशो षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसु नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति शेखचक्रौ रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशो षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसु नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति शेखचक्रौ रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशो षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसु नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति शेखचक्रौ रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशो षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसु नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति शेखचक्रौ रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशो षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसु नवमं दिनकृत् प्रोक्तं
दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति एकचक्रो रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशो षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसु नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति एकचक्रो रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशो षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसु नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति एकचक्रो रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशो षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसु नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति एकचक्रो रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशो षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसु नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति एकचक्रो रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशो षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसु नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति एकचक्रो रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः
आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशु षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसु नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति एकचक्रो रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशु षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसु नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति एकचक्रो रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशु षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसु नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति एकचक्रो रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशु षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसु नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति एकचक्रो रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशु षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसु नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति एकचक्रो रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पंचमं तु सहस्रांशु षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसु नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं
द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। एकचक्रो रथो यस्य दिव्यः कनकभूषणः स मे भवतु सुप्रीतः पञ्चहस्तो दिवाकरः। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशो षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वश्च अष्टमं तु विभावसु नवमं दिनकृत् प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रयीमूर्तिर्द्वादशं सूर्य एव च द्वादशादित्यनामानि प्रातःकाले पठेन्नरः दुःखप्रणाशनं चैव सर्वदुःखं च नश्यति। श्री आदित्यद्वादशनामस्तोत्रम् श्री आदित्यार्पणमस्तु। ओम श्री आदित्याय नमः।